श्रीगुरुभ्यो नमः। अथ षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च। दक्षो विरिञ्च तनयोद मनोस्तनूजां लब्ध्वा प्रसू प्रसूतिमगसोटश तापकन्याः धर्मे त्रयोदश ततौ पितृषु स्वाहामविर्बुधिसुतनु अवि स्वाहामविभुजि ततिं गिरिशे त्वतंशे मूर्तिर्हि धर्मगृहिणी शुशुवे भवन्तं नारायणं नरसकं महितानुभावम् यज्जन्मनि प्रमुदिता कृतदूर्यघोषा पुष्पोत्करान् प्रववृषुर् नुनुः सुरौकाः तथैव सहस्रकवचं कवचैः सागस्रवत्सरतमः समराभिलव्यैः पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटमुमन् शिष्टैककङ्कटममुं निहतां सलीलम् अत्वा सरत्नुपतिसन्नभि मोक्षधर्मम् त्वं भ्रातृमान् पत्रिकाश्रम मध्यमातसीः चक्रोधते समद्गोप्ल निस्सगात्मा दिव्याङ्गना परिवृतं प्रजिगायमारम् कामो वसन्तमलयानिल कन्दुशाली कान्ताकटाक्षविशिगैर्विगसद्विलासैः विद्यन्मुहुर्मुहुरगम्बमुनीक्ष्य सत्वां पीतस्त्वया जगते मृदुहासपाजा भीत्यालमङ्गज वसन्त सुराङ्गनावः मन्मानसं त्विह जुषत्वमिति ब्रुवाणः त्वौ विस्मयेन परितस्त्वधामदैषां राधस्य स्वपरिचारक कादराक्षिः सम्मोहनाय मिलिता मदनादयस्ते त्वत्तादासिकपरिमलै किलमोगमापुः तत्तान्वया च जगृहुस्त्रय त्रपयैव सर्वासि गर्वसमनीं पुनरुर्वचिन्तां दृष्ट्वोर्वशीं तव कथाञ्च निशम्य चक्रः पर्याकुलो जनिभवन् महिमावमर्शात् एवं प्रशान्तरमणीय तरावधारान् त्वत्थोदिको वरद कृष्ण तनुस्तुमेव दक्षस्तु धातु रतिलालनया रजोऽन्तः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येनो व्यरुन्तस भवत्तनुमेव शर्वम् यज्ञेश वैरभिसिने स्वसिधाव्यमानी वृत्तेशमर्तितमहः सतुकृत शिशः देवप्रसादितहरादत् लब्धजीवः त्वत्पूरिदकृतवरः पुनरापशान्तिं सत्वं प्रशान्तिकरपाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ सप्तदशम् अथ सप्तदशं दशकं गुरुचरितवर्णनम् उत्तानपादनृपते मधुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्या सुनीतिरिति भर्तुरनातृदासा त्वमेव नित्यमगति चरणं गताभूत् अङ्गे विदुःसुरुचिपुत्रग उत्तमन्तं दृष्ट्वा ध्रुव किल सुनीति सुतोक्तिरोक्ष्यन्
आशिक्षिपे किल शिशु सुतरां सुरुच्या दुःसन्त्यजा खलु भवत् विमुखैरसूया त्वन्मोदिते पितृपश्यति तारवस्ये दूरन् दृक्तिनिकतश्जगतो निजाम्बाम् सा स्वकर्मकति सन्तरानय पुंसाम् त्वत्पादमेव चरणं शिशवे शशंस आकन्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य न करात् किल पञ्चवर्षग सन्दृष्ट नारद निवेदित मन्त्रमार्गग त्वमारराधा तपसा मधुकाननान्ते नाते विषण्णहृतये नगरीं गतेन श्रीनारदेन परिसान्विदसिद्धवृद्धौ बालस्त्वधर्म बालस्थवदर्पितमनाक्रम वर्तितेन ये कठोरतपसा किल पञ्चमासान् तावत्तपोबलनिरुच् निरुच्छ निरुच्छवसिते दिगन्ते देवातिदस्तुमुतयन् करुणात् चेताः तद्रुवचित्रसनिलीनमते पुरस्तात् आविर्बभूवित विभो गरुडाधिरूढः त्वद्दर्शन प्रमथभारतरङ्गितं तं दृक्त्यां दृक्त्यां निमग्नमिव रूपरसाय नेते दुष्टूषमानमवगम्य कपोलदेशे सम्पृष्टवानसि धरेण कथाधरेण तावत् विभूत विमलं प्रणुवन्दमेनम् आपाशथास्त्वमवगम्य तथीयभावं राज्यं शिरं समनुभूय भजस्वपूयः सर्वोत्तरं ध्रुवपुतौ विनिवृद्धिहीनम् इद्यूषिक्षित् त्वयि गते निरूपनन्दनोऽसौ आनन्दिताखिल जनो न करीमुपेतः प्रेमे चिरं भवत्नुग्रह पूर्णकामः दाते गते च वनमाधृतराज्यभारः यक्षेण देवनिगते पुनरोत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरधो मनुज्ञा यान् शान्त्या प्रसन्न हृदया धनतादु भेदात् स्वभक्तिमेव सुदृढाम अवृणोन्महात्मा अन्धे भवत्पुरुषनितविमानयातग मात्रा समन् ध्रुवपते मुदितोऽयमास्ते एवं सुहृत्य जनपालन लोलधिस्त्वं वातालयाधिपनिरुन्धि मम मामयौघान् इति श्रीमन्नारायणीये तिरुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ अष्टादशं दशकं ऋतुचरितवर्णनं जातश्चित्रुवकुल एव कीर्तेः अङ्गस्य व्यजनि सुतः सवेन नामा तत्तोषौ व्यदितमतिः स राजवर्यः त्वत्पादे निजितमनावनङ्गतोऽभूत् पापोभिक्षितितल पालनाय वेनः दौरात्यैरुपनिगित कठोरवीर्यग सर्वेभ्यो निजबलमेव सम्प्रशंसन् चक्रेदव यजनात् ययन्य रौत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनबुधिर्न कश्च नेति त्वन्निन्दावसनपरो मुनीश्वरैस्तैः शापाग्नौ सलपदाशमनायि वेनः तन्नाशात् खल
जनभीरुकैर्मुनीन्द्रैः तन्मात्रचिरपरिरक्षिते ततङ्गे त्यक्ता हे परिमदिथा तथोरुदण्डात् चोर्दण्डे परिमितिथे परिमतिथे त्वमाविरासीः विज्ञातप्रतिभृतितापशोभदिष्टैः सुदात्यै परिणुत भावि भूरि वीर्यः वेणात्यकपलितसम्पदन् धरित्री आख्यानिदान् निजधनुषा समामगाक्षी भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवात्यै समुचितचारु भाजनेषु अन्नाधीन्यविलक्षितानि यानि तानि स्वच्छन्दं सुरभिदनु मधुतहस्त्वम् आत्मानै यजति मकैस्त्वयि त्वयि त्रिधामन् आरब्धे सततमवाजिमेतयाके स्पर्धालुशतमखयेत्य नीशवेषग हृद्वाश्वन्तवदनयात् पराधितो भूत् देवेन्द्रं मुहिरिति वाजिनं हरन्तं वह्नौतं मुनिवरमण्डले जुगुषौ जुहुषौ रुन्धा रुन्धाने कमलभव क्रोधः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षदात् स्वयं स्वम् तत्तत्त्वौ वरमुपलभ्य भक्तिमेघां गङ्गां देवी गीतपथकथाभिदेव शिरस्थं मुनिनिवहम् हितानि संसन् ऐशिष्टात् सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं तदा नः स्वात्मानं स्वयमगमो वनान्दसेवी तत्तादृक्पृथुव पुरीशसत्वरं मे रोगौगं प्रशमय वादगेगवासिन् इति श्रीमन्नारायणीये कृतचरितवर्णनं नाम अष्टादशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ एकोनविंशं दशकं प्राचेतसकथानुवर्णनं कृतोऽस्तु नप्ता पृथुधर्मकर्मटः प्राचीनवर्गिर्युवतौ शतत्कृतौ प्राचेतसो नाम सुचेतस सुसि प्राचेतसो नाम सुचेतसस्तुतान् अजीजनत्वत्करुणाङ्कुरानिव पितृशुश्रूषा निरतस्य शासनात् भवत्तपस्या विरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशी मनोहरम् तथा भवत्तीर्थमितं समागतः भवो भवत्सेवकदर्शनात् दर्शनादृतः प्रकाशमाशाक्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवत्वम् स्तवन् जपन्तस्तममी जलान्त्रे भवन्तमाशे विषातयुतं समाः भवत्सुखास्मातरसादमीक्ष्वियान् पूर्वकालो ध्रुववन्न शीघ्रता तपोभिरेक्षाम् अतिमात्रवर्तिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि देशां गृकयातनारद प्रदर्शितात्मा भवतात्मता ययौ कृपाबलेनैव पुरस्प्रचेतसां प्रकाशमागाः पतकेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभ्रष्टाभिरुतं चिदद्युतिः
प्रचेतसान् तावत याचतमाभि त्वमेव कारुण्यभरात्वरानताः भवद्विषिन्तापि शिवाय देहिनां भवत्वशौ रुद्रनुतिश्च कामता अवाप्यगान्तान् तनयां महीरुहां दयारमत्वन् दशलक्षवत्सरीन् सुतोऽस्तु दक्षो ननु तत्क्षणाच्छ सुतोऽस्तु तक्षो ननु तत् सुतोक्षु तक्षो ननु तत्क्षणाच्छ मां प्रयास्यदेदित्यगतो मुतैव तान् ततश्च ते भूतलरोतिनस्तरून् कृतादगन्तो गृहेण वारिताः द्रुमैश्च तत्तान् तनयामवाप्यदाम् त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतन् कृतात्वराः प्रचेदसो नारदलब्धया धिया अवापुरानन्दपतन्तदाविताः त्वमीश वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतस कथानुवर्णनं नाम एकोनविंशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते